ऋतुश्च मे व्रतं च मे होरात्रिका वृष्ट्या मृगत्तरं धरे च मे यज्ञेन कल्पेताम् वर्माच मे भट्टाच मे त्रैविच मे दित्यवा च मे दित्यौगे च मे पञ्जाविच मे पञ्जावी च मे त्रिभत्तश्च मे यवाश्च मे दुर्योगे च मे भट्टवाच्च मे भट्टौगे च मे उक्षा च मे वसा च बर्षभच्च मे वेगच्च मे नट्वा च मे धेनुश्च महागुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् स्तोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे धृत्रश्च मे पञ्च च मे सप्त च मे नव च मगेकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मगेकत्रिकम् त्रिगुंसच्च मे ददस्तच्च मे तौ च मे द्वादश च मे षोडश च मे विगुंसतिश्च मे चतुर्विगुंसतिश्च मे अष्टाविंशतिश्च मे द्वात्रिगुंसच्च मे तत्रिगुंसच्च मे चत्वारिगुंसच्च मे चतुश्चत्वारिगुंसच्च मे अष्टाचत्वारिगुंसच्च मे द्वादश्च प्रथमच्च विसच्च क्रतुश्च शुभच्च मोर्ध्वाचो विस्नियस्यान्द्यागरस्य दश्च भुवनश्च भुवनश्चाधिपतिश्च इदादे बहोर्मनुर्यज्ञने बृहस्पतिरुत्तापतानि सगुंसिषद्विस्मे देवा सोक्तमाज प्रतिबिंबा धर्मामाजुगुंसे मधुमनिट्टे मधुजनिट्टे मधुभट्ट्याभिमधुपदिट्ट्या